शुक्लां वरधरं विष्णुं शिशुवर्णं चतुर्भ्यं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुःसाक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नूतन जलधर ऋतजे गोपवधू कीतुकूल चौराजा तस्मै कृष्णाय नमः। संसार महीरुहस्य बीजाय चूड़ामणि कृत विधुर्वलयी कृत भाव वासुकिः भवो भवतु भव्याय लीला तांडव पंडितः। तर्हि एतावत्पर्यन्तम् आत्मनः तत्र निरूपणम् आरब्धम्। इदानीं तत्र देहादिव्यतिरिक्तः आत्मा, देहादिर्नाम देहः अपि न इन्द्रियमपि न इत्येवं रूपेण आत्मा तु देहादिव्यतिरिक्तः इति सिद्धान्तः। तत्र चार्वाकाणां तत्र मतं भवति देहः एव आत्मा, शरीरमेव आत्मा इति। तन्मतम् उपन्यस्य प्रकृते इदानीं खण्ड्यते। ननु शरीरस्यैव कर्तृत्वमस्तु। पूर्वं किमुक्तं, करणादिकं यथा वा कुठारः छिदाकरणं यत् यः भवति कुठारः, तत्तावत् कर्तारं विना यथा वा फलं न उत्पादयितुं शक्नोति, एवमेव इन्द्रियाण्यपि कर्तारं विना ज्ञानम् उत्पादयितुं न शक्नुवन्ति इत्येवं रूपेण, अतः इन्द्रियाद्यव्यतिरिक्तः, शरीर इन्द्रियादिव्यतिरिक्तः एव आत्मा इति उक्तम्। इदानीमत्र आशंका शरीरस्यैव कर्तृत्वम् अस्तु, नाम शरीरः शरीरमेव तत्र कर्ता इति भवतु, शरीरापेक्षया अतिरिक्तं मास्तु इति आशंका। शरीरस्य न चैतन्यं मृतेषु व्यभिचारतः तथा त्वञ्चेदिन्द्रियाणाम् उपघाते कथं स्मृतिः। एवं यदा पूर्वपक्षे स्थिते तस्य समाधानमुच्यते, शरीरस्य न चैतन्यं, शरीरस्य न चैतन्यं नाम प्रकृते ज्ञानं, ज्ञानादिमत्वम् अथवा ज्ञानादि, तत् शरीरस्य न भवति किमर्थं मृतेषु व्यभिचारतः, मृतशरीरे ज्ञानस्य अभावात्। तथात्वञ्चेदिन्द्रियाणाम्, एवमेव शरीरस्य यथा न चैतन्यं तथैव इन्द्रियाणामपि चैतन्यं न, इन्द्रियाणामपि ज्ञानं न भवति। किमर्थम् इति चेत् उपघाते कथं स्मृतिः, यदि इन्द्रियमेव आत्मा स्यात्, नाम इन्द्रिये एव ज्ञानादिकं स्यात्, तर्हि इन्द्रियस्य नाशे सति पुनः स्मरणं यदिन्द्र पूर्वं दृष्टस्य स्मरणम् अनन्तरं भवति, तादृशस्मरणं न स्यात् इति उच्यते। तत् कथमिति अग्रे किञ्चित् विवरणं तत्र भवति। ननु चैतन्यं ज्ञानादिकमेव, ज्ञानादिकमेव चैतन्यं, चैतन्यं नाम किं, ज्ञानादिकं नाम आत्मनि विद्यमानयोग्यविशेषगुणाः एव तत्र चैतन्यशब्देन अभिप्रेताः भवन्ति। मुक्तात्मनां त्वन्मते इव मृतशरीराणामपि तदभावे काक्षितिः। तर् यदुक्तं पूर्वं, शरीरस्य तावत् ज्ञानादिकं न भवति, चैतन्यं यद् ज्ञानादिकं तत् शरीरस्य न भवति, किमर्थं मृतेषु व्यभिचारतः इत्युक्तं। मृतशरीरे यदि शरीरः शरीरमेव आत्मा, शरीरमेव आत्मा स्यात्, तत्रैव च यदि ज्ञानादिकं स्यात्, तर्हि मृतशरीरे एपि अपि तस्यात्, किन्तु मृतशरीरे तु तन्नैव दृश्यते, अतः मृतशरीरेषु व्यभिचारतः तस्माद् हेतोः शरीरस्य चैतन्यं न भवति इति यदुक्तं, तस्य उपरि इदानीम् इदानीम् आशंका क्रियते यत् नैयायिकानां त्वन्मते इव, नाम नैयायिकानां मते, नाम सिद्धान्ते, नैयायिकानां सिद्धान्ते यथात्वा मुक्तात्मनां, नैयायिकानां मते किमस्ति, आत्मा यः देहादिव्यतिरिक्तः तत्र स एव ज्ञानादि मान् भवति, ज्ञानादि ज्ञानादिकं तत्रैव भवति इति उच्यते। किन्तु सिद्धान्ते यदा मुक्तात्मा भवति, यदा मोक्षः तेन प्राप्यते, तदुत्तरं मुक्तात्मनि न किञ्चित् ज्ञानादिकम् उत्पद्यते इति उच्यते। तर्हि आत्मनः देहादिव्यतिरिक्तत्वम् अङ्गीकृत्य तस्यैव आत्मनः ज्ञानाद्याश्रयत्व अङ्गीकर्तृमते, तव मते नाम नैयायिकमते अपि मुक्तात्मनि यथा वा ज्ञानादिकं न उत्पद्यते, तद्वत् मम मते नाम चार्वाकाणामपि मते मृतशरीराणाम् अपि, मृतशरीराम् इदानीं मुक्तात्म स्थानीयमापन्नं, तत्रापि यथा वा मुक्तात्मनि ज्ञानं न उत्पद्यते, तद्वत् मृतशरीरेपि ज्ञानं न उत्पद्यते इति कृत्वा न कापि क्षतिरस्ति, अतः शरीरमेव आत्मा भवतु। तत् कथं साधयन्ति इति चेत् प्राणाभावेन ज्ञानाभावस्य सिद्धेरिति, यत्र प्राणः तत्र ज्ञानम्,
इति तत्र व्याप्तिरङ्गीक्रियते अस्माभिः तथा च यस्मिन् शरीरे प्राणः भवति तस्मिन्नेव शरीरे ज्ञानं भवति यस्मिन् शरीरे प्राणं प्राणः नास्ति नाम मृतशरीरम् इत्यस्य अभिप्रायः कः तस्मिन् शरीरे प्राणवायुर्नास्ति इत्यर्थः तथा च यस्मिन् शरीरे प्राणः नास्ति तदभावात् प्राणाभावादेव हेतोः ज्ञानाभावः इत्यपि सिद्ध्यति इत्यतः शरीरस्यैव चैतन्यं भवतु इति आशंका इति चेन्न न भवति किमर्थं शरीरस्य चैतन्ये यदि शरीरादिकमेव ज्ञानाद्य आश्रयं स्यात् तदा बाल्ये विलोकितस्य स्थाविरे स्मरणानुपपत्तेः बाल्यावस्थायां यत् अनुभूतं नाम स्मरणं प्रति किं कारणम् अनुभवः अनुभवजन्य संस्कारश्च तथा च बाल्ये यत् अनुभूतं तत् अस्माभिः स्थाविरे नाम तदुत्तरं कदाचित् तत् स्मर्यते अनन्तरावस्थायां तत् स्मर्यते एतादृश स्मरणं न स्यात् किमर्थं शरीरमेव यदि ज्ञानाद्याश्रयः तथा च यस्मिन् अनुभवः तस्मिन्नेव स्मृतिरपि उत्पद्यते किन्तु यदि शरीरमेव इदानीम् अनुभवस्य आश्रयः स्यात् तर्हि बाल्यशरीरं यौवनशरीरं स्थावितशरीरम् इति भिन्नं वस्तुगत्या प्रत्यहम् अस्माकं शरीरं भिन्नमेव भवति किमर्थं तत्र अत्यन्तसूक्ष्म अवयवानां नाशः भवति नूतनानाम् अवयवानाम् उत्पत्तिर्भवति यद् डेड् सेल्स् अथवा न्यू सेल्स् इति उच्यते तत् सर्वम् शरीरस्य अवयवः एव तथा च अवयवस्य नाशे अवयविना विनाशः तर्हि यत् शरीरं ह्यः आसीत् अद्य प्रातः तत् शरीरं नास्ति यतः यत् केशादिविशिष्टं शरीरं ह्यः आसीत् तस्य केशस्य पतने सति अद्य पुनः नूतनमेव शरीरम् अथवा नूतनकेशः यदि उत्पद्यते तर्हि इदं नूतनमेव शरीरं भवति तर्हि बाल्ये यत् शरीरं तद्भिन्नं स्थाविरे यत् शरीरं तच्च भिन्नं भवति तथा च बाल्यशरीरं यत् अनुभवस्य आश्रयः तत् नष्टं स्थाविरावस्थायाम् इति कृत्वा बाल्ये अनुभूतस्य स्थाविरे स्मरणं नैव स्यात् आश्रयस्य अनुभवाश्रयस्य नाशात् बाल्ये विलोकितस्य विलोकितस्य इत्यनेन किं दृष्टम् इत्यभिप्राय नाम अनुभूतम् अनुभवः तत्र अभिप्रेतः तदि तस्य स्थाविरे स्मरणानुपपत्तेः शरीराणाम् अवयव उपचय अपचयैः उत्पाद विनाश शालित्वात् शरीरावयवानां उपचयः अपचयः उपचयः नाम नूतनस्य अवयवस्य उत्पत्तिः संयोगः अपचयः नाम नाशः तस्य अभावः नाशः इति तेन शरीरस्य उत्पाद विनाशः तावत् अङ्गीकर्तव्यमेव भवति इत्यतः शरीरस्य चैतन्यं न भवति इति तर्हि तस्य उपरि इदानीम् आशंका क्रियते न च पूर्वशरीरोत्पन्नसंस्कारेण द्वितीयशरीरे संस्कारः उपपद्यते इति वाच्यम् तत्र स्मरणं प्रति यथा वा अनुभवः अपेक्षते तद्वत् संस्कारोऽप्यपेक्षते तथा च अस्माभिरेवं कल्प्यते इति नाम पूर्वपक्षिणामेवम् आशयः यत् बाल्यशरीरे किञ्चित् अनुभूतम् अनुभवः क्षणिकः यतः ज्ञानं खलु अनुभवः ज्ञानं सर्वमपि नाम योग्यविभुविशेषगुणानां स्वोत्तरविशेषगुणनाश्यत्वम् इति नियमेन तत्र तस्य द्विक्षणावस्थायित्वमेव अङ्गीकर्तव्यं तर्हि एवञ्च अनुभवः बाल्यशरीरे उत्पन्नम् अनु उत्पन्नः स च नष्टः किन्तु अनुभवेन तु कश्चित् संस्कारः जायते स तु तथैव अस्ति तत्संस्कारविशिष्टं बाल्यशरीरम् इदानीं यदा नूतनं शरीरम् उत्पद्यते तदा द्वितीयशरीरं प्रथमं शरीरं यदि बाल्यशरीरम् इति स्वीकुर्मः तर्हि यौवनशरीरं द्वितीयं शरीरम् इति स्वीकुर्मः तर्हि यौवनशरीरे पूर्वं यत् बाल्यशरीरे यः संस्कारः आसीत् तेन संस्कारेण द्वितीये शरीरे यौवनशरीरे पुनः संस्कारान्तरम् उत्पद्यते तेन संस्कारेण संस्कारान्तरम् उत्पद्यते इत्येवं रूपेण स्थाविरवस्थापर्यन्तं यावन्ति शरीराणि भवन्ति तावत्सु शरीरेषु नूतनानि संस्काराण्युत्पद्यन्ते इति कृत्वा संस्कारस्तावत् तथैव अनुवर्तते इति कृत्वा संस्कारस्य सद्भावात् उद्बोधके सति स्मरणम् इति सम्भवति इत्यतः बाल्ये अनुभूतस्य विलोकितस्य स्थाविरे स्मरणानुपपत्तिरिति नास्ति यतः संस्कारः नूतनः तत्र नूतनशरीरे तावद् उत्पद्यते इत्यतः क्लेशः नास्ति न च पूर्वशरीरोत्पन्नसंस्कारेण द्वितीयशरीरे संस्कारः उपपद्यते द्वितीयशरीरं नाम यत्किञ्चित् नूतनशरीरम् इत्यभिप्रायः
पूर्व शरीरोत्पन्न संस्कारेण नूतन शरीरे संस्कारांतरम समान विषयक उत्पद्यते अतः स्मरणं तावद् उपपद्यते इत्यतः शरीरस्यैव चैतन्यं भवतु इति चेत् उच्यते अनंत संस्कार कल्पने गौरवात् तर्हि कति संस्काराः कल्प्यन्ते एकस्मिन् विषये चेत् एकस्यैव विषयस्य नाम एक विषयकं नाम यत्किञ्चित् विषयकं विषयकः यः संस्कारः तस्यैव इदानीम् अनन्तकल्पना अस्ति नाम बाल्ये घटः अनुभूतः घटविषयकसंस्कारः जातः तस्य स्थाविरवस्थापर्यन्तं यावन्ति शरीराणि भवन्ति घटविषयकसंस्काराणि तावन्ति तत्र कल्पनीयानि भव संस्काराः तावन्तः तत्र कल्पनीयाः भवन्ति इदानीं पश्यन्तु एकः एव विषयः किम् अस्माभिरनुभूयते वा तथा नास्ति बहवः विषयाः अनुभूयन्ते तर्हि अनन्तविषयक अनंत संस्काराणां तत्र कल्पना कर्तव्या यदि शरीरे एव चैतन्यं स्यात् तर्हि अनंत संस्काराः कल्पनीयाः भवन्ति इति कृत्वा तत् कल्पय तत्र गौरवं आनन्द्यरूपं तत्र गौरवमस्ति इत्यतः एवं रीत्या शरीरस्य चैतन्यम् इति वक्तुं नैव शक्यते एवमेव शरीरस्य चैतन्ये बालकस्य स्तन्यपाने प्रवृत्तिर्न स्याद् इदमन्यदेकं तत्र कारणं भवति यत् शरीरे चैतन्यं नास्ति इत्यत्र किम् इति चेत् बालकस्य इत्यस्य अभिप्रायः कः सद्यो जातः नाम इदानीमेव उत्पन्नः मातुः गर्भात् सः बहिरागतः यः बालः सः प्रथमवारं यदा स्तन्यपानं करोति स्तन्यपानम् अवश्यं करोति बालः सद्यः करोति तर्हि स्तन्यपाने प्रवृत्तिर्न स्यात् तस्य स्तन्यपानं तावत् दृश्यते स्तन्यपानं किम् अस्ति तत् कर्म नाम व्यापारः नाम कर्म कर्म यत्र कर्म भवति तत्र पूर्वं किमपेक्षते अस्माभिः ज्ञायते जानाति इच्छति यतते ततः कर्म इति खलु तर्हि तस्य इष्टसाधनता ज्ञानं तदुत्तरम् इच्छा तदुत्तरं प्रवृत्तिः तदुत्तरमेव कर्म तर्हि स्तन्यपानविषय स्तन्यपानं मम इष्टसाधनमिति ज्ञानं तदुत्तरं स्तन्यपानम् अहं करवाणि इति इच्छा तदुत्तरं स्तन्यपानोद्देशिका प्रवृत्तिः तदुत्तरमेव च स्तन्यपानम् इति वक्तव्यं किन्तु इदानीमेव उत्पन्नस्य बालकस्य स्तन्यपानस्य यदपेक्षितं तत् ज्ञानम् इष्टसाधनता ज्ञानादिकं यदस्ति ज्ञाने इच्छा कृतयः तेषां कथं वा उत्पत्तिः स्यात् यदि शरीरे इदानीमेव उत्पन्नं तच्छरीरं तर्हि तस्मिन् शरीरे तत्र स्तन्यपानविषयकं ज्ञानम् उत्पद्यते इति वक्तुं तत्र किमपि सामग्री उपपादयितुं नैव शक्यते तेन तु सहजतया एव तथा नाम बालः स्तन्यपानं करोति इति तु दृश्यते तदेव उच्यते अत्र एवं शरीरस्य चैतन्ये बालकस्य स्तन्यपाने प्रवर्तिर्न स्यात् किमर्थम् इष्टसाधनता ज्ञानस्य तद्धेतुत्वात् स्तन्यपानहेतुत्वात् इष्टसाधनता ज्ञानं स्तन्यपानहेतुः तदानीम् इष्टसाधनता स्मारकाभावात् अनुभवः नास्ति भवतु अनुभवः नास्ति स्मरति सः स्तन्यपानं स्मरति अतः स्तन्यपानधर्मिक इष्टसाधनताप्रकारकं स्मरणं तत्रोत्पद्यते चेत् स्मरणं प्रति किं कारणं स्मरणं प्रति अनुभवः संस्कारश्चापेक्षते कारणं भवति तर्हि अनुभवः कुतो जायते कस्मात् जायते तदानीमेव जायते इति वक्तुं शक्यते वा नास्ति इति कृत्वा इष्टसाधनता ज्ञानस्य तद्धेतुत्वात् तदानीं नाम सद्योजातस्य प्रथमवारम् स्तन्यपान अवस्थायां तस्मिन् काले तदानीम् इष्टसाधनता स्मारकाभावात् मन्मतेतु नाम सिद्धान्तिनां मते तु किमस्ति जन्मान्तरानुभूतेष्टसाधनत्वस्य तदानीं स्मरणादेव प्रवृत्तिः यदि आत्मा तत्र चैतन्य ज्ञानादि आश्रयः इत्यङ्गीक्रियते तर्हि बालकस्य स्तन्यपानप्रवृत्तिः सूपपादः किमर्थम् इति चेत् तत्र इष्टसाधनता स्मरणमुत्पद्यते स्मरणं कस्मात् भवति अनुभवेन भवति अनुभवः कदा जातः कदाचित् जन्मान्तरे जातः जन्मान्तरे अनुभवः जातः तेन संस्कारः अस्ति सः संस्कारः तथैव अवशिष्टः इदानीम् उत्पत्तिवशात् यदा मातुर्गर्भात् सः बहिरागच्छति तदेव उद्बोधकं तत्र उद्बोधकस्य सद्भावात् तस्य इष्टसाधनता नाम स्तन्यपानधर्मकेष्टसाधनता स्मरणं जायते तेनेच्छा तेन तया च प्रवृत्तिः तत उत्तरं स्तन्यपानम् इत्येवं रूपेण तत्र उपपादयितुं शक्यते इति
तर्हि पुनराशङ्का न च जन्मान्तरानुभूतम् अन्यदपि स्मर्यताम्। तर्हि तेन जन्मान्तरे यथा केवलं स्तन्यपानं किं तेन अनुभूतं बहु बहु तावत् तेन अनुभूतं, तत् सर्वमपि तदानीं स्मर्येत सः, किन्तु तथा किमर्थं न स्मरति इति चेत् उद्बोधकाभावात्। स्मरणं प्रति यथा वा संस्कारः अनुभवः इत्यादिकम् अपेक्षते, तद्वत् उद्बोधकं किञ्चित् अपेक्षते। यतः सर्वदा न हि अस्माभिः सर्वं स्मर्यते, यत्किञ्चिदपेक्षितं तदानीमेव स्मर्यते। अपेक्षितम् इत्यस्य अभिप्रायः कः? तत्र उद्बोधकं यद्भवति तद्वशात् यः संस्कारः उद्बुद्धः भवति तस्य संस्कारस्य यः विषयः तद्विषयकं स्मरणं जायते इति नियमः। अतः तत्र अन्यत् किमर्थं न स्मर्यते, यत् जन्मान्तरे अनुभूतं किमर्थं न स्मर्यते इति चेत् उद्बोधकं नास्ति इति कृत्वा न स्मर्यते। स्तन्यपानं तु कुतः स्मर्यते इति चेत् उद्बोधकस्य सत्त्वात्। अत्र तु अनायत्या जीवनादृष्टमेवोद्बोधकं। तर्हि प्रकृते नाम यदा बालः उत्पद्यते तर्हि तत्र किम् उद्बोधकम् इति चेत् जीवनादृष्टमेवोद्बोधकम्, अदृष्टं तत्रोद्बोधकं, जीवनादृष्टं तत्र, जीवनादृष्टम् इति तस्य नाम। अदृष्टं नाम किं? पुनः पापपुण्ययोः विषये, पापपुण्ययोः सञ्चय समुदायः समुदायस्यैव अदृष्टम् इति संज्ञा। तर्हि तत्र अदृष्टं तत्र कारणम्। अतः एव पूर्वं कदाचित् आगतं खलु, यत्कार्यं यदृष्टाधीनं तत् तदुपभोगं साक्षात् परम्परया वा जनयत्येव इति आगतं। तर्हि सर्वत्र सर्वस्मिन् कार्ये अदृष्टं सर्वदा किञ्चित् निमित्तकारणं भवत्येव। तर्हि तत्र उद्बोधकं प्रकृते किम् इति चेत् जीवनादृष्टं तत्रोद्बोधकं। तत्र तादृशस्य उद्बोधकस्य सद्भावात् तत्र स्मरणमुत्पद्यते, तेन च प्रवर्तते तरसः कुत्र? स्तन्यपाने। इत्थञ्च संस्कारस्य अनादितया आत्मनः अनादित्वसिद्धौ अनादिभावस्य नाश असम्भवात् नित्यत्वं सिद्ध्यति इति बोध्यम्। इदानीम् आत्मा इदानीं कथं किम् इदानीं बालकस्य स्तन्यपाने प्रवृत्तिदर्शनेन इदानीम् आत्मा तावत् अतिरिक्तः, देहादि व्यतिरिक्तः इति ज्ञायते। स च आत्मा अनादिः, किमर्थं? संस्कारस्य अनादित्वात्। यः येन संस्का यस्य संस्कारस्य उद्बोधवशात् सः स्मरति, सः संस्कारः कदा अस्ति, कदा प्रभृति अस्ति इत्यत्र किमपि तत्र नियामकं नास्ति। संसारः अनादिः, अस्माकं सिद्धान्तः तथा अस्ति। एवं संस्कारोऽपि तत्र अनादिः। अतः अनादि आश्रयः संस्कारः कुत्र तिष्ठति? आत्मनि तिष्ठति। इदानीं देहादि व्यतिरिक्तत्वम् आत्मनः साधितं, स च आत्मा अनादिसंस्काराश्रयः इत्यपि इदानीं साधितं। यतः अनादिसंस्काराश्रयः सोऽपि अनादिः एव स्यात्। आदिमतः नाम उत्पत्तिशीलस्य अनादिसंस्काराश्रयत्वं न सम्भवति। किमर्थं? तद् आश्रित्य तिष्ठति खलु। अतः अनादिः आत्मा अपि अनादि स्यात्। अनादिभावस्य नित्यत्वं कल्पनीयं भावपदार्थस्य। अनादिभावस्य नाम अनादि यः भावपदार्थः, तस्य तु नित्यत्वम् अवश्यं कल्पनीयं भवति इति। एवं युक्त्या आत्मनः नित्यत्वं साध्यते। इत्थञ्च संस्कारस्य अनादितया आत्मनः अनादित्वसिद्धौ। अनादित्वं किमर्थं सिद्ध्यति? अनाद्याश्रयत्वात् अनादित्वम्, अनादि संस्काराश्रयत्वात् आत्मनः अनादित्वसिद्धौ। अनादिभावस्य आत्मनः, अनादिरूप अनादेः भावपदार्थस्य आत्मनः नाश असम्भवात्। यः अनादिः भावपदार्थः सः न नश्यति इति व्याप्तिः। तत्र किमपि बाधकं व्यभिचारः कुत्रापि नैव दृश्यते। अतः अनादिभावस्य नाश असम्भवात् तस्य नित्यत्वं। नित्यत्वं नाम किम्? यद् प्रागभावाप्रतियोगित्वे सति ध्वंसाप्रतियोगित्वम्। इदानीम् अनादित्वम् उपपादितं, तेन प्रागभाव अप्रतियोगित्वं साधितम्। इदानीं नाशाप्रतियोगित्वमपि साध्यते, तर्हि तदेव खलु तत्र नित्यत्वम्। अतः एवं रीत्या आत्मा देहादिव्यतिरिक्तः नित्यश्च इति सिद्धम् इति। तर्हि अनेन शरीरस्यैव चैतन्यं भवतु इति मतम् अत्र खण्डितं भवति। अत्रैव स्थापयामः।